सोमवृष्णयं भवावायस्य तङ्गधे आप्यायस्वतमेतुते विश्वतः सोमवृष्णयं भवावाय सों दधिक्रावण्णोकारजं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखागर्पणायोगं जिदारजत दधिक्रावण्णोकारजं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखागर्पणायोगं जिदारजवः मधुवातारदायते मधुच्चरन्ति सिन्धवः माध्वीर्नः सन्दोषधीः मधुनक्तमुदोषधि मधुमत्पार्थिवकं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्याय जन्मने स्वादुरिन्द्राय दुहवीदुनाम्ने स्वादुरमित्राय वरुणाय वायवे बृहस्पते मधुमाङ्गदाभ्यः शर्करया स्नापयामि। ओम नमः शिवाय ज्योतिरचितेजोषि देवो वस्तविदोत्पुना त्वच्छिद्रेण पवित्रेण मधो सूर्यस्य रश्मिभिः।